ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं गीतायाः अष्टादशाध्यायं पठामः। अष्टादशाध्याये धृतिविषये इदानीं चर्चा वर्तते। धृतिः इति कीदृशी धृतिः तथा ततः प्रागपि ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः इति ज्ञानं त्रिविधं कर्म त्रिविधम् एवमेव कर्ता त्रिविधः इत्येवम् उक्तम्। अनन्तरं च बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु इति बुद्धेः भेदं सात्विकी बुद्धिः कथं भवति राजसी बुद्धिः कथं भवति इत्येवं तामसी कथं भवति इत्येवम् उक्तवान्। एवमेव धृतिः बुद्धिः धृतिः इति शब्दद्वयं वर्तते। बुद्धिः नाम निश्चयात्मिका बुद्धिः अर्थात निश्चयात्मिका बुद्धि वृत्तिः निश्चयात्मिका वृत्तिः अर्थात बुद्धिः विषयान् परिशील्य एतत् करणीयं वा न करणीयं वा इति निश्चिनोति खलु। निश्चयं करोति तदानीं यदि सात्विकं ज्ञानं वर्तते चेत् सात्विकः कर्ता भवति। सात्विकः कर्ता सः सम्यक् विरहितः सन् निश्चयं स्वीकरोति। यदि राजसज्ञानं भवति चेत् रागद्वेषयुक्तः भवति। रागद्वेषयुक्तः सम्यक् निर्णयं स्वीकर्तुं न शक्नोति। बुद्धिः एवं भवति। तामसबुद्धिः इत्युक्ते यत् अहं वदामि तदेव सत्यम् इत्येवं रूपेण सः चिन्तयति। एवं तत्र तेषां बुद्धिः भवति। धृतिः इत्युक्ते धृतिः सर्वेषां भवति, परन्तु कीदृशी धृतिः इति सात्विकी धृतिः इत्युक्ते तत्र किं त्रयस्त्रिंशत्तमश्लोके वा त्रयस्त्रिंशत्तमश्लोके सात्विकी बुद्धिविषये धृतिविषये अस्माभिः दृष्टम्। धृतिः नाम का? धृतिः इत्युक्ते धारणावती मेधा इति। अर्थात् एकः निश्चयः स्वीकृतः। निश्चय एवं करणीयमिति किमपि चिन्तितमस्ति, तत् कार्यरूपेण आनेतव्यं खलु। कार्यरूपेण आनेतुं धृतिः इत्युक्ते विल् पवर् तस्य अपेक्षा वर्तते। धृतिः इत्युक्ते डिटर्मिनेशन् फार्टिट्यूड् इति वदामः। धृतिः नास्ति चेत् यद्यपि बलवान् भवति मनुष्यः, तथापि युद्धरङ्गे यदि धृतिः नास्ति चेत् सः भीरुः भूत्वा पुनः निवर्तते। एवं धृतिः अपि अत्यन्तं मुख्यः विषयः धृतिः इति। धृतिः सात्विकी धृतिः इत्युक्ते कथं प्रवर्तते? सात्विकं ज्ञानम् आत्मज्ञानविषये साधनमार्गे एवं निवृत्तिमार्गे प्रवृत्तिञ्च निवृत्तिञ्च इति उक्तवन्तः खलु। श्रीकृष्णः उक्तवान् खलु। श्रीकृष्णः प्रवृत्तिञ्च निवृत्तिञ्च कार्याकार्ये भयाभये इत्येवम् उक्तवान्। एवं प्रवृत्तिं जानाति। एवं मनः प्राणेन्द्रियः क्रियाः धारयति। मनः प्राणेन्द्रिय मनसः कर्माणि इन्द्रियाणां कर्माणि मनः प्राणकर्माणि इत्यानि सर्वाणि कर्माणि कायिक मानस वाचिक क्रियाः सर्वाः अपि धारयति इत्युक्ते कंट्रोल नियमयति इति नियन्त्रयति नियमयति नियच्छति इत्येवं कथं यो अव्यभिचारिण्या वृत्त्या योगेन च। अव्यभिचारिणी वृत्तिः अर्थात तत्र धृतिः अव्यभिचारिणी धृतिः एकः धारणा डिटर्मिनेशन् स्वीकृतं धारणा अस्ति। अव्यभिचारिणी धृतिः तत्र निश्चितात् मार्गात् अन्यत्र न गच्छति इत्येवं निश्चयेन कार्यसिद्धिः भविष्यति इत्येव। कार्यसिद्धिः इत्युक्ते कीदृशं कार्यं? नित्यसमाध्यनुगतया इत्यपि शङ्कराचार्याः लिखन्ति। समाधि इति शब्दस्य नित्यसमाध्यनुगतया सम्यग्ज्ञानम् अतः शङ्काररहितं वर्तते। बुद्धिः अपि सम्यक् निश्चयं करोति। तदा
धृतिरपि स्थिरा भवति, अस्थिरा न भवति। इतस्ततः करणीयं वा न करणीयं वा इति मार्गमध्ये धृतिहीनः न भविष्यति। एवं धृतिः अपि स्थिरा भवति इति। इदानीं तु राजसी धृतिः कीदृशी, तामसी धृतिः कीदृशी इति द्रष्टव्यम्। अनन्तरं श्रीकृष्णः सुखम् एतावत्पर्यन्तं सर्वाणि कर्ता कथं भवति, कर्म कथं भवति, क्रिया कथं भवति इत्यादि विषय, बुद्धिः धृतिः इत्यादि विषये उक्तवान्। इदानीं धृतिविषये श्लोकद्वयं वर्तते। तदनन्तरं सुखविषये वर्तते, वदति श्रीकृष्णः। इदानीं तु चतुस्त्रिंशत्तमश्लोकं पठामः। तत्र राजसी धृतिः कीदृशी इति तत्र तस्मिन् श्लोके उक्तमस्ति। श्रीनिवास कृपया पठतु। तथैवाचल यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। यया तु धर्मकामार्थान् इति एक एव शब्दः। धृत्या धारयते हे अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। हे अर्जुन सा धृतिः राजसी। पुनः पार्थ इत्यपि संबोधन वर्तते। सा धृतिः राजसी का, यया धृत्या मनुष्यः अथवा मनुष्यः एव, मनुष्यः यया धृत्या धर्मकामार्थान् धृत्या धारयते। धर्मश्च कामश्च अर्थश्च, सामान्यतः धर्म धर्म अर्थ काम मोक्ष इति चत्वारः पुरुषार्थाः इति वदामः खलु। धर्मः अर्थः कामः मोक्षः इति। तत्र प्रथमत्रयं धर्मः अर्थः कामः इति प्रथमत्रयं त्रिवर्गः इति कथ्यते। त्रिवर्गः अत्र धर्म काम अर्थ इति इत्येवम् उक्तं। तत्र भेदः नास्ति। धर्मश्च धर्म कामार्थाः इति अर्थः इति कथं, धर्मश्च कामश्च अर्थश्च इति धर्म कामार्थाः इति तान् धर्म कामार्थान् धृत्या धारयते। धृत्या इत्युक्ते अवश्यं धर्मः करणीयः, अवश्यं मया अर्थः प्राप्तव्यः, अवश्यं मया कामः भोक्तव्यः, कामः प्राप्तव्यः भोक्तव्यः इत्येवं धृतिः वर्तते एव। धृत्या धारयते। अत्र कीदृशाः जनाः अत्र उक्ताः। अत्र अपवर्गविषये, त्रिवर्गविषये चिन्ता वर्तते, परन्तु अपवर्गविषये चिन्ता नास्ति। तत्र किं धर्म धर्मकार्याणि करोति, धर्मः अर्थः कामः, त्रयाणामपि त्रयाणां विषये अपि चिन्ता वर्तते अस्य मनुष्यस्य। सः किं किं करोति, कर्माणि करोति, सम्यक् कर्माणि करोति। धर्मः इत्युक्ते धर्माचरणं करोति, अर्थात् नित्यकर्माणि करोति। एवमेव काम्यकर्माणि करोति। दानम् अपि ददाति। एवमेव तीर्थयात्रा इत्यादिकमपि करोति। सर्वाणि करोति, यत् यत् शास्त्रविहितं वर्तते तत् सर्वमपि करोति धर्मविषये। एवमेव एवमेव कामः कामः इत्युक्ते यद्यत् वर्तते धर्मसम्बद्धः अथवा धर्मसम्बद्धः न, शास्त्रसम्मतः कामः यद्वर्तते, कामः अपि प्राप्तुमिच्छति। एवमेव अर्थस्यापि चिन्तनं वर्तते। धनं प्राप्तव्यम् इति चिन्तनं वर्तते। धनमूलमिदं जगति इति वदामः खलु। एवमेव धनस्य प्राधान्यं सः जानाति। धनस्य प्राधान्यम् इत्युक्ते माता निन्दति न अभिनन्दति, पिता भ्राता न सम्भाषते इति भर्तृहरिणा उक्तं खलु। एवं सोऽपि चिन्तयति। एवं धर्मार्थकामानां विषये एव चिन्तनं वर्तते। अनेके जनाः एवं वर्तन्ते। अनेके लोके उत्तमाः जनाः इति वयं चिन्तयामः। ओ, लोके अयं महा धर्मवीरः इत्यपि कदाचित् जनानां बिरुदं वर्तते। धर्मवीरः इत्युक्ते धर्मकार्ये सर्वदा तत्र धनदानं करोति। एवमेव सर्वत्र तस्य यानि वस्तूनि अपेक्षितानि तानि सर्वाण्यपि आनयति इत्येवं बहवः जनाः एवं वर्तन्ते।
एवं धर्मकार्येषु वर्तते एव। उदाहरणतया घनपाठी वर्तते, अथवा याज्ञिकः, कश्चित् याज्ञिकः वर्तते, यज्ञादीनि अनेकान् यज्ञान् आचरति। एवमेव घनपाठी भवति, वेदाध्ययनं करोति, परन्तु आत्मज्ञानविषये कदापि चिन्ता न कृतं तेन। तादृशाः जनाः अपि अत्र वक्तव्याः। अनन्तरं च कथं कस्मात् कारणात् इत्युक्ते प्रसङ्गेन फलाकाङ्क्षी इत्यपि उक्तं। प्रसङ्गेन अर्थात् धर्मप्रसङ्गे वा कामप्रसङ्गे वा अर्थप्रसङ्गे वा यदा यदा तस्य प्रसक्तिः आगच्छति, धर्मप्रसक्तिः आगच्छति इति चिन्तयतु, तदानीं धर्माचरणं करोति। कामविषये कामं प्राप्नोति, एवमेव अर्थविषये एवं यत्र यत्र धर्माचरणप्रसङ्गे वा अर्थ सम्पादन प्रसङ्गे वा अथवा काम प्राप्ति प्रसङ्गे वा प्रसङ्गेन फलाकाङ्क्षी भवति। फलाकाङ्क्षी अर्थात् तस्य फलमिच्छति। स्वर्गं यज्ञादीन् कृत्वा अहं भोक्ष्ये, यज्ञे यक्ष्ये, दास्यामि, मोदिष्ये इति पूर्वं श्रीकृष्णेन उक्तं खलु। एवं फलाकाङ्क्षी भवति। अनेन किं द्रष्टव्यं, पूर्वश्लोके फलाकाङ्क्षी इति यद्यपि न उक्तम्, इदानीम् अस्माभिः चिन्तनीयम्। पूर्वश्लोके यदि वयं पश्यामः चेत् धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन अव्यभिचारिण्या धृतिः सा पार्थ सात्विकी इति 33 श्लोके उक्तं खलु। तत्र अफलाकाङ्क्षी इति न उक्तम्। अस्मिन् श्लोके यया तु पूर्वोक्तविपरीतेन अयं महाशयः फलाकाङ्क्षी इत्युक्तम्। अनेन किं ज्ञातव्यम् अस्माभिः, पूर्वश्लोके यः उक्तः, पूर्वश्लोके यः मनुष्यः उक्तः अथवा या धृतिः उक्ता, तत्र फलाकाङ्क्षा न वर्तते इति अत्र ज्ञातव्यम्। अस्मिन् श्लोके अस्य पुरुषस्य, मनुष्यः यया धृत्या एवं धारयति, सः फलाकाङ्क्षी एव भवति। तादृशी धृतिः राजसी धृतिः इति अत्र। यद्यपि साधकाय युक्ता न भवति, साधकाय ईदृशी धृतिः युक्ता न भवति, परन्तु समाजे आवश्यकी भवति इति मन्ये। समाजे आवश्यकी एव भवति, नो चेत् जनाः नाभिनन्दन्ति। जनाः नाभिनन्दन्ति, समाजे किमपि समाजस्य वृद्धिः इत्यपि न भवति। समाजे अवश्यं वर्तते। यदि वयं इच्छामः नेच्छामः चेदपि समाजे सर्वे जनाः बहवः जनाः एवमेव भवन्ति। बहवः धार्मिकाः जनाः एवमेव भवन्ति इति अत्र एतेषां विषये तादृशी तेषां धृतिः कीदृशी वर्तते इति अत्र विषयः। इदानीं तामसी धृतिः कीदृशी इति अनन्तरश्लोके तामसी धृतिः कथं वर्तते इति श्रीनिवासः पठतु। तथैवाचार्य। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। यया स्वप्नं भयं शोकं विषादं मदम् एव च न विमुञ्चति दुर्मेधाः। धृतिः दुर्मेधा इति तत्र विसर्गलोपः न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी इत्यत्र विसर्गलोपः वर्तते। दुर्मेधाः धृतिः सा पार्थ तामसी इत्येवमत्र पार्थ, हे पार्थ, यया धृत्या मनुष्यः धृत्या मनुष्यः स्वप्नं भयं शोकं विषादं मदम् एव च, सर्वे शब्दाः तत्र प्रथमा न द्वितीया विभक्तौ। स्वप्नं न मुञ्चति, भयं न मुञ्चति, शोकं न मुञ्च भयं शोकः इति शब्दः खलु। एवमेव विषादः मदः इति शब्दः। विषादं न मुञ्चति, मदं न मुञ्चति, न विमुञ्चति दुर्मेधाः इति। अस्य विशेषणं किम्, अस्य अत्र महाशयस्य विशेषणं किम् इत्युक्ते दुर्मेधाः इति। दुर्मेधाः इत्युक्ते दुष्टा मेधा यस्य सः दुर्मेधाः इति।
शङ्कराचार्याणां भाष्ये कुत्सितमेधाः इति ते लिखन्ति। कुत्सितमेधाः, कुत्सित अर्थात् कुत्सिता मेधा यस्य सः सर्वान् विषयान् विपरीतरूपेण पश्यति। एवं यया स्वप्नम् इत्युक्ते अत्र स्वप्नं ड्रीम् इति न स्वीकरणीयं, परन्तु निद्रा इति स्वीकरणीया। ड्रीम् न, परन्तु निद्रा एव अत्र, अर्थात् अति निद्राशीलः इति। अत्र सर्वत्रापि स्वप्नं भयं शोकम् इत्युक्ते अस्माकं सर्वेषामपि कदाचित् किञ्चिदिव भयं भवति, कदाचित् शोकं भवति, शोकः भवति, कदाचित् भयं वर्तते, कदाचित् विषादः वर्तते। परन्तु अत्र तदेव तस्य स्वभावः इति अत्र ज्ञातव्यं। सुनिद्राशीलः, निद्रा अतिनिद्रालुः, एवमेव अतिभयग्रस्तः इत्येवं सर्वत्र सर्वेषु विषयेषु भयग्रस्तो भवति। एवमेव सर्वेषु विषयेषु शोकग्रस्तो भवति। मया अहं न कर्तुं शक्नोमि इत्येवं तत्र कान्फिडेन्स्, लैक् आफ् कान्फिडेन्स् इति वदामः खलु, शोकग्रस्तो भवति। अत्र अनन्तरं च विषादं, शोकं विषादम् इति, शोकः विषादः इति शब्दद्वयं वर्तते। शोकः इति मनसः विषयः, विषादः इति सामान्यतः वयं विषादः इत्युक्ते मनसः विषयः इति स्वीकुर्मः, परन्तु अत्र भाष्ये इन्द्रियाणां ग्लानिः इत्युक्तं। शोकः इत्यत्र मनसः विषयः उक्तः खलु, शोकः इत्यस्मिन् शब्दे। अत्र विषादः इत्युक्ते इन्द्रियाणां ग्लानिः इति शङ्कराचार्याणां अन्येषां विषयं विषादं, विषादम् इन्द्रिय अवसादम् इति, इन्द्रियाणाम् अवसादम्, अवसीदति सीदन्ति मम गात्राणि इति अर्जुनेन उक्तं खलु, अर्थात् मै लिम्स् आर् कोलाप्सिङ्ग् इत्येवं, सीदन्ति मम गात्राणि, सीदन्ति विषीदन्ति। एवं विषादः इत्युक्ते इन्द्रियाणां ग्लानिः इति शङ्कराचार्याणां भाष्ये विषादं विषण्णताम् इति ते लिखन्ति। विषण्णताम् आनन्दगिरिव्याख्यायां विषण्णताम् इन्द्रियाणां ग्लानिम् इति आनन्दगिरिव्याख्यायां वर्तते। विषण्णताम् इन्द्रियाणां ग्लानिम्, इन्द्रियाणां ग्लानिः इत्युक्ते लिम्स् आर् कोलाप्सिङ्ग् एवं, अर्थात् भयवशात् वा शोकवशात्, शोकः इति मनसः स्थितिः, तेन कारणेन इन्द्रियाण्यपि सीदन्ति, इन्द्रियाण्यपि सीदन्ति विषेदन्ति इति। एवम् इन्द्रियाणां ग्लानिः मदमेव च। मदः कस्मात् इत्युक्ते पश्यन्तु, मदः मदः बहुमन्यमानः, मदः विषयसेवाम् आत्मनः बहुमन्यमानः मत्त इव इति। विषयसेवाम् आत्मनः विषयसेवां बहुमन्यमानः, अर्थात् अयं महाशयः विषयलोलुपः। इन्द्रियविषयान् सर्वदा इच्छति एव, इन्द्रियविषयान् एव इच्छति। मदमेव च, अत्र मधुसूदनसरस्वत्याः व्याख्यायां मदम् अशास्त्रीयविषयसेवोन्मुखत्वम् इति ते लिखन्ति। अशास्त्रीयविषयसेवा उन्मुखत्वम्, उन्मुखत्वं तः सः कुत्र उन्मुखो भवति, उन्मुखः पराङ्मुखः इति खलु। उन्मुखः इत्युक्ते तस्मिन् मार्गे गन्तुम् इच्छति, पराङ्मुखः इत्युक्ते तस्मिन् मार्गे गन्तुं नेच्छति इति। अत्र विषयसेवोन्मुखत्वम्, कुत्रापि अशास्त्रीयविषय, शास्त्रीयविषयाणां सेवा न, अशास्त्रीयविषयेषु विषयाणां सेवने उन्मुखत्वं वर्तते इति अत्र। यया न विमुञ्चति एव, एतावत्पर्यन्तं धारयते धारयते इत्युक्तं खलु। पूर्वश्लोकयोः किमुक्तं, धृतिः धृत्या धारयते इति, मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृत्या यया धारयते इति उक्तम्। अत्र तु न विमुञ्चति इति, धारयति इति न विमुञ्चति इत्युक्ते धारयति इत्येव अर्थः, परन्तु विपरीतः शब्देन अत्र उच्यते। न विमुञ्चति अर्थात् धारयति, न विमुञ्चति इत्युक्ते यद्यपि कश्चित् श्रेयोभिलाषी आगत्य वदति, यथा मारीचः वदति रावणं प्रति, एवं न करणीयमिति, सुलभाः पुरुषा राजन् सततं प्रियवादिनः इत्येवं वदति खलु। एवं यः कश्चित् श्रेयोभिलाषी आगत्य वदति चेद् अपि सः न विमुञ्चति इति अर्थः। एवं निद्रालुः मा भूः इति कश्चित् वदति,
अथवा अतिभयग्रस्तः भयग्रस्तेन न भवितव्यमिति वा शोकग्रस्तेन न भवितव्यमिति वा एवं अशास्त्रीयविषयेषु तव प्रवृत्तिः वर्तते एवं मास्तु इति वदति चेत् तदानीं तदानीमपि न विमुञ्चति दुर्मेधा कुत्सिता मेधा अस्य इति कारणात् यत् तेन गृहीतमस्ति न विमुञ्चति यत्तु कृत्स्नवद् एकस्मिन् विषये इति श्लोके वयम् अस्माभिः दृष्टं खलु कृत्स्नवद् एकस्मिन् विषये एव एकं विषयं स्वीकृत्य तदेव सत्यम् इति वदति खलु अतः मदम् अशास्त्रीयविषयसेवोन्मुखत्वं सर्वदा वर्तते एव एवं विषयसेवा एव बहुमन्यमानः इति बहुमन्यमानः इत्युक्ते तदेव करणीयं तदेव कर्तव्यं विषयसेवा एव कर्तव्या अन्यथा जीवनं विफलम् इति बहवः जनाः एवं वर्तन्ते अस्य किमपि वैस् वर्तते वा एवं जोक्स् अपि वर्तन्ते खलु वयमपि बहुषु प्रदेशेषु बहुभ्यः मित्रेभ्यः वयं शृणुमः अपि ओ अस्य किमपि वैस् वर्तते वा अयं काफी पिबति वा सिगरेट् पिबति वा सुरां पिबति वा किमपि नास्ति चेत् जीवनं व्यर्थमेव इति इति केचन एवं एवं विधाः जनाः वर्तन्ते किमपि वैस् इत्युक्ते विषयसेवा काचित् विषयसेवा अवश्यं करणीया नो चेत् जीवनं व्यर्थमिति एव केचन जनाः मन्यन्ते खलु तादृशाः जनाः अत्र उक्ताः निद्रालभः एवमेव भयग्रस्ताः शोक विषादशीलाः एवमेव मदवशात् विषयसेवावशात् ते सर्वदा सेवायामेव रताः भवन्ति इति तादृशी धृतिः हे पार्थ तामसी धृतिः इति अत्र विषयः इदानीम् इदानीं सर्वाणि कर्माणि उक्तानि सात्विकं कर्म कथं भवति राजसं कर्म कथं भवति इति सर्वे कर्तारः कथं भवन्ति इत्यपि उक्तं ज्ञानं कीदृशमिति उक्तम् इदानीं तेषां सर्वेषामपि फलं वर्तते खलु अनेकानि कर्माणि अस्माभिः क्रियन्ते तेषां फलमपि वर्तते फलं किं कस्मात् कारणात् वयं कर्माणि कुर्मः इत्युक्ते सर्वे जनाः सुखप्राप्तये एव कर्माणि कुर्वन्ति खलु प्राणिनः सर्वेपि सुखं प्राप्तव्यम् इत्येव कर्माणि कुर्वन्ति उदाहरणतया अहम् इदानीं भगवद्गीतायाः किमपि श्लोकस्य अध्यापनं वा किमपि वा करोमि कस्मात् कारणात् करोमि इत्युक्ते मम सुखाय एव अहं सन्तोषम् अनेन मम सुखं प्राप्यते अहं काश्चन व्याख्याः पठामि तत्र व्याख्यानां पठने किञ्चिदिव आनन्दः वर्तते इत्येवं अहमपि सुखार्थी भवान् अथवा भवती अपि सुखार्थिनी एव तस्मात् कारणात् इत्युक्ते एतत् किञ्चिदिव उत्तमं वर्तते अत्र अस्मिन् ग्रन्थे श्रीकृष्णेन उत्तमाः विषयाः उक्ताः तेषां श्रवणेन अस्माकं बुद्धेः विकासः भवति इति भवन्तः चिन्तयन्ति खलु एवं सुखार्थिनः भवन्तः अपि एवं सर्वे प्राणिनः सुखार्थमेव सर्वाणि कर्माणि कुर्वन्ति परन्तु सुखे अपि भेदः भवति वेदान्ती कश्चित् एकस्मिन् मार्गे सुखप्राप्तिमिच्छति एवमेव धनार्थी कस्मिंश्चित् मार्गे सुखमिच्छति एवमेव कामार्थिना पानशीलः इति स्वीकरोति कश्चित् सर्वदा सायङ्कालसमये सर्व पानशालां गत्वा पानगोष्ठीं कृत्वा किञ्चिदिव मत्तः भूत्वा गृहं प्रति आगच्छति खलु तादृशाः जनाः तस्य सुखं तत्र अस्ति सुखस्य विषयेपि त्रिविधं भवति सात्विकं सुखं राजसं सुखं तामसं सुखम् इति अत्र इदानीम् अस्माभिः एवं तदेव द्रष्टव्यं सुखं कीदृशं भवति अत्यन्तम् उत्तमः इत्युक्ते सैकालजि इति वदामः खलु अस्माकं मनस्तत्त्वस्य विश्लेषणं सर्वं सम्यक् कृतमस्ति अत्र पठतु श्रीनिवास तथैव आचार्य सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासात् प्रमते यत्र दुःखान्तं च निगच्छति सुखं तु इदानीं
त्रिविधं शृणु मे भरतर्षभ। हे भरतर्षभ, भरतवंशे ऋषभ इव श्रेष्ठ, ऋषभ इव इत्युक्ते भरतवंश श्रेष्ठः इति। हे भरतवंश श्रेष्ठ, भरतर्षभ, अभ्यासात् रमते यत्र दुःखान्तं च निगच्छति। दुःखान्तम् इत्युक्ते दुःखस्य अन्तः, दुःखान्तः, दुःखान्तं प्राप्नोति। निगच्छति इत्युक्ते निश्चयेन निगच्छति, निश्चयेन प्राप्नोति। दुःखान्तं निगच्छति इत्युक्ते निश्चयेन सुखं प्राप्नोति इति। दुःखान्तं प्राप्नोति, दुःखान्तम् इत्युक्ते आत्यन्तिक दुःखान्तं न, दुःखान्तः न, आत्यन्तिक दुःखान्तः केवलम् आत्मज्ञानेन एव भवति। विषयसेवायां मधुपानेनापि किञ्चिदिव दुःखान्तं प्राप्नोति सः। गृहे कलहः भवति वा, किमपि अन्यत् भवति वा, केवलं मदमत्तः वा, गृहेण कलहं नास्ति चेदपि मदमत्तः सर्वदा एवं मया एवं भवितव्यम् इत्येवं चिन्तयति खलु। तस्य सोऽपि सुखान्तं दुःखान्तं गच्छति तात्कालिकरूपेण, तात्कालिकरूपेण सुखं भवति, नो चेत् सुखान्तं न दुःखान्तं निगच्छति। अन्यथा सः तत्र न गच्छेत् खलु। यदि सुखं न प्राप्यते इति तस्य भावना वर्तते चेत् सः मधुशालां न गच्छति, अथवा अन्यानि कुकर्माणि न करोति। कुकर्मकरणेन, कुकर्माणाम् आचरणेन सुखं भवति इति सः चिन्तयति खलु। तात्कालिकं सुखं तत्र वर्तते, सुखस्य अनुभवं तत्र कार्यकरणसमये वा कार्य समाप्तेः समनन्तरमेव, इमिडियेट्लि इति समनन्तरमेव तस्य किञ्चिदेव सुखं सुखानुभूतिः भवति, परन्तु भवति। अनन्तरं किं भवति, परिणामे, परिणामे इत्युक्ते कालान्तरे, कालान्तरे किं भवति इति अत्र विषयः खलु। कश्चित् विद्यार्थी वर्तते इति चिन्तयतु, सः कालेज् अथवा कलाशालां प्रति न गच्छति, सिनेमा वीक्षणे एव सर्वदा समयं यापयति। तत् तात्कालिकं सुखं वर्तते, परन्तु अनन्तरकाले तस्य स्थितिः कीदृशी इत्युक्ते अनन्तरकाले सः तत्र वीथीषु भ्रमन् वर्तते, किमपि कस्मिन् कुत्रापि योग्यः न भवति, कुत्रापि योग्यः न भवति खलु। एवं तस्य परिणामकाले दुःखमेव भवति, परिणामकाले दुःखमेव भवति। अतः कीदृशं सुखम् उत्तमं, कीदृशं सुखं मध्यमं, कीदृशं सुखम् अधमम् इति अस्माभिः ज्ञातव्यम्। अत्र तदेव अत्र श्रीकृष्णः वक्ष्यति। सुखं तु इदानीं त्रिविधं शृणु मे भरतर्षभ। सुलभः शब्दः एव। सुखप्राप्तिविषये भिन्नाः मार्गाः सन्ति, भिन्नाः मार्गाः अवलम्ब्यन्ते मनुष्यैः। वेदान्ती एकं मार्गम् अवलम्बते, सुखार्थी अथवा अर्थार्थी अथवा धनार्थी एकं मार्गम् अवलम्बते, एवमेव तामसः जनः अन्यं मार्गम् अवलम्बते। एवं मार्गाः भिन्नाः अवलम्ब्यन्ते मनुष्यैः। एवं भिन्नमार्गेषु तेषां कर्माणि भवन्ति इति, तेषां फलमपि भिन्नं भवति इति। अभ्यासात् रमते यत्र, अभ्यासः, अभ्यासः इत्युक्ते पुनः पुनः एकस्य विषयस्य सेवनं, शास्त्राभ्यासः इति वदामः चेत् किं शास्त्राभ्यासः इत्युक्ते पुनः पुनः श्रवणं करणीयम्, अथवा किञ्चित् वैराग्याभ्यासः इति वदामः। वैराग्याभ्यासः इत्युक्ते किं, वैराग्यस्य अभ्यासः, उदाहरणतया मम रागद्वेषादयः सन्ति इति चिन्तयन्तु। अस्मिन् सन्दर्भे मया किं कृतम् इति तस्य परिशीलनम्, आत्मपरिशीलनं करणीयं। कामः मया उदाहरणतया क्रोधः अथवा कोपः कथं निवारणीयः इति अहं चिन्तयामि, अहं चिन्तनं करोमि चेत् एवं सर्वदा आत्मावलोकनं करोमि। आत्मावलोकनम् इत्युक्ते आत्मपरिशीलनं करोमि, परिशील्य मम चित्तमालिन्यम् अपसारयितुं प्रयत्नं करोमि। एवं करोमि चेत् तदानीमेव सः वैराग्य अभ्यासः इति। रागस्य अपसरणं, रागस्य इत्युक्ते अटैच्मेण्ट् इति वदामः खलु, तस्य अपसारणं तस्य अभ्यासः करणीयः, नो चेत् अभ्यासं विना किमपि न सिद्ध्यति। अत्रापि अभ्यासात् किं तत्र सात्विकपुरुषस्यापि अभ्यासः वर्तते, सात्विककर्मसु अभ्यासः वर्तते। राजसपुरुषस्य राजसकर्मसु अभ्यासः वर्तते,
तामसपुरुषस्य तामसकर्मसु अभ्यासः वर्तते। एवम् अभ्यासात् पुनः पुनः सेवनात् अथवा पौनःपुन्येन सेवनात् इति वक्तव्यम्। एवं पुनः पुनः सात्विकः पुरुषः पुनः पुनः श्रवणं करोति। राजसः पुरुषः पुनः पुनः कर्माणि अनुष्ठाय स्वर्गप्राप्तिं वा किमपि अन्यत् वा वाञ्छति। तामसः पुरुषः विषयसेवने एव ओ तत्र किमस्ति अत्रैव सुखमस्ति इति तत्र किमस्ति कः दृष्टवान् अत्र सुखं वर्तते इदानीं दुष्टं फलम् अत्रैव अस्ति इति चार्वाकाः यदा यदा यथा वदन्ति तथा एव अस्माकं चलनचित्रेषु अपि गीतानि अपि श्रूयन्ते खलु। एवम् अयं तामसः जनः एवं चिन्तयति। अभ्यासात् रमते रमते इत्युक्ते सन्तोषं प्राप्नोति रमते अनुभवति रतिम् अनुभवति इति रमते यत्र रमते। परन्तु सात्विकाभ्यासे प्रारम्भसमये किञ्चिदिव क्लेशं भवति क्लेशः भवति प्रारम्भसमये अस्माकं वैराग्याभ्यासः करणीयः श्रवणादिकं करणीयम् इत्युक्ते प्रारम्भसमये किञ्चित् कश्चित् श्रमः क्लेशः वर्तते। परन्तु शनैः शनैः सः क्लेशः निवर्तते। अभ्यासात् रमते अभ्यासात् रमते प्रथमसमागमे श्रवणे एव अथवा शास्त्रस्य अध्ययने प्रारम्भसमये एव रतिः वर्तते इति न वक्तुं शक्नुमः। अभ्यासात् रमते। एवम् अभ्यासात् रमते यत्र दुःखान्तञ्च निगच्छति। अत्र तात्कालिकं सुखं भवति वा शाश्वतं सुखं भवति वा दीर्घकालिकदृष्ट्या अथवा दीर्घकालिकदृष्ट्या इत्युक्ते अनन्तरकाले कालान्तरे यदि सुखी भवति वा दुःखी भवति वा इति अत्र विषयः। एवम् अनन्तरश्लोकेषु त्रिषु श्लोकेषु इदानीं तत्र सात्विकं सुखं कथं भवति राजसं कथं भवति इति उक्तम्। अनन्तरश्लोकमपि एकं पठामः इति मन्ये। यत्तदग्रे विषमिव पठामः वा तथैव आचार्य। श्रीनिवास? तथैव ओके। आचार्य। यत्तदग्रे विषमिव यत्तदग्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम्। उत्तमम्। यत् तत् अग्रे विषम् इव यत् तत् अग्रे विषमिव परिणामे अमृतोपमम् इति एक एव शब्दः। अमृतेन उपमा यस्य तत् अमृतोपमम् तत् सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् इति एक एव शब्दः। आत्मबुद्धिः इत्युक्ते स्वस्य बुद्धिः आत्मनः बुद्धिः बुद्धिः इत्युक्ते निश्चयात्मिका बुद्धिः बुद्धेः प्रसादः प्रसादः इत्युक्ते कः? प्रसादः इत्युक्ते नैर्मल्यं स्वच्छता बुद्धेः प्रसादः। प्रसादः इत्युक्ते प्रसन्नता प्रसन्नता बुद्धेः नैर्मल्यं स्वच्छता इति वदामः खलु। स्वच्छता कथं वर्तते कदा वर्तते? यदि अस्माकं सात्विकं ज्ञानं वर्तते तदानीं सात्विकः कर्ता भवति। सात्विकः कर्ता सात्विकी तस्य सात्विकी बुद्धिः भवति। सात्विकी बुद्धिः इत्युक्ते बुद्धेः नैर्मल्यवशात् सः सम्यक् निश्चयं करोति इति खलु अस्माभिः दृष्टं पूर्वश्लोकेषु। सात्विकी बुद्धिः कथं भवति इत्युक्ते तत्र रागद्वेषविरहितः सः अत एव सम्यक् निश्चयान् स्वीकरोति सम्यक् विषयस्य परिशीलनं करोति सर्वान् विषयान् तत्र किं कार्यं किम् अकार्यं किम् इति सर्वमपि ज्ञात्वा परिशील्य सः निश्चयं स्वीकरोति खलु। एवं आत्मबुद्धिप्रसादः भवति चेत् एवं भवति। आत्मबुद्धिप्रसादजं सुखम् आत्मनः बुद्धिः आत्मबुद्धिः अथवा अर्थात् स्वस्य बुद्धिः बुद्धेः प्रसादः अर्थात् बुद्धेः नैर्मल्यम् तस्मात् जातम् आत्मबुद्धिप्रसादजम् इति। अस्माकं बुद्धेः नैर्मल्यवशात् यत् जातं यत् सुखं जातं तत् अस्माकं बुद्धेः स्वच्छतावशात् नैर्मल्यवशात् यत् सुखं जायते तत् सुखमिति। किं तत् प्रथमम् अग्रे अग्रे इत्युक्ते आरम्भकाले विषमिव वर्तते। तत्र शङ्कराचार्याः लिखन्ति ज्ञान वैराग्य ध्यान समाध्यारम्भे इति लिखन्ति ते। अत्यन्त आयासपूर्वकत्वात् आयासः भवति इति। ज्ञानाभ्यासः ज्ञानसम्पादनम् इत्युक्ते गुरोः समीपं गमनम् इत्यादिकं भवति खलु।
इदानीन्तनकाले जनाः श्रोतुमपि नेच्छन्ति। इदानीन्तनकाले 5 निमेषेषु एव आत्मज्ञानी न भवितव्यं मया इति ते चिन्तयन्ति। एकस्मिन् विषये घण्टापर्यन्तं श्रोतुमपि तेषां मनः न नेच्छति। घण्टापर्यन्तं मनः एकत्र न तिष्ठति इत्येव शास्त्रं सैकालजिस्ट् वदन्ति। अटेन्शन् स्पान् न भवति इति। अटेन्शन् स्पान् 15 निमेषात्मपर्यन्तमेव भवति। तदानीं किमपि तद् इण्टर्वెल् भवतु, ब्रेक् भवतु, अनन्तरमेव किमपि वक्तुं शक्यते इति। एवम् अस्माकं मनः अत्यन्तं सुन्नितं जातम् इदानीं, सुनिश्चितं जातं। परन्तु पूर्वस्मिन् काले एषा बुद्धिः एव नासीत्। एषा आचार्यः वदति स्म, घण्टाद्वयम् अपि वदति स्म, जनाः अत्यन्तश्रद्धया शृण्वन्ति। यदा श्रवणे एव आनन्दः वर्तते इति। अत्र ज्ञान, परन्तु आरम्भकाले किञ्चिदिव क्लेशः वर्तते। विषयस्य ज्ञानं, विषयः यदि मनसि आरूढः भवति तदानीं सुखस्य अनुभवः भवति इति। यत्तदग्रे ज्ञान वैराग्य ध्यान समाध्यारम्भे वैराग्याभ्यासः, एवमेव ध्यानाभ्यासः। ध्यानाभ्याससमये अपि मनः इतस्तत्र गच्छति खलु। ध्यानं नाम किम्? एकत्र मनसः एकीकरणम्, एकस्मिन्नेव विषये मनसः एकाग्रीकरणं। किं तत्र तुल्यप्रत्ययसन्ततिः इति शङ्कराचार्यैः उक्तं खलु। अन्यत्र तैलधारावत् तुल्यप्रत्ययसन्ततिः, तुल्य चित्तवृत्तेः सन्ततिः इत्युक्ते तत्र चैन् इति। असंकीर्णा च अतत्प्रत्ययैः, असंकीर्ण अनडाइल्यूटेड बाय और अनअडल्टरेटेड बाय अदर थॉट्स इति एवं तेषां निर्वचनं वर्तते। एवं ध्यानाभ्यासः अपि आरम्भकाले क्लेशाय भवति, न तु सुखाय। एवमेव समाधि आरम्भकाले एव एवं एते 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 सर्वे विषयाः अपि आरम्भसमये क्लेशदायिनः, अनन्तरकाले सुखदायिनः एव। यत्तदग्रे विषमिव परिणामे अमृतोपमम्। परिणामे इत्युक्ते शङ्कराचार्याः पुनः लिखन्ति ज्ञानवैराग्यादि परिपाकज सुखमिति। ज्ञानवैराग्यादि परिपाकज, परिपाकवशात् यत् सुखं जायते तत् परिपाकजम् इत्युक्ते परिपाकवशात् जातं, परिपाकात् जातम् अथवा परिपाकवशात् यत् सुखं लब्धमस्ति, अस्माभिः अनुभूतं वर्तते, तत् सुखं सात्विकं प्रोक्तम् इति। बुद्धेः नैर्मल्यवशात् यत् सुखं जायते तत् सुखं सात्विकं सुखम् इति। आत्मबुद्धिप्रसादजम् इति अत्यन्तम् उत्तमः समासः। आत्मबुद्धिप्रसादः इति। आत्मबुद्धेः प्रसादः इत्युक्ते बुद्धेः नैर्मल्यं, बुद्धेः स्वच्छता यदि स्वच्छता भवति चेत् अस्माकं निश्चयः अपि सम्यक् भवति। तेन निश्चयेन यत् कर्म वयं कुर्मः तेन अस्माकं सुखमपि भवति इति अत्र विषयः। तत् सुखं परिणामे अमृतोपमं भवति। परिणामे इत्युक्ते अनन्तरकाले, कालान्तरे यदा ज्ञानवैराग्यादि परिपाकज सुखमिति, तेषां परिपाकवशात्, ज्ञानस्य परिपाकवशात्, वैराग्यस्य परिपाकवशात् महत् सुखं लभ्यते। यदि वैराग्यस्य परिपाकः नास्ति चेत् कदापि सुखं न भवति। एतत् प्राप्तव्यम् इति सर्वदा विषयाणां विषये चिन्तनमेव भवति। शनैः वैराग्यप्राप्तिः भवति चेत् तदानीं सुखप्राप्तिः भवति इति अत्र वैराग्याभ्यासः इति अस्माभिः अभ्यस्तव्य। यदि न अभ्यस्तव्यः, यदि अभ्यासः न भवति चेत् तस्य सुखस्य अनुभवः अपि न भवेत्। एवम् अत्र विषयः। अत्र विरमामः। कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। श्रीनिवास? प्रश्नः नास्ति आचार्य, धन्यवादः। तर्हि अत्र विरमामः। हरिः ओम् तत्सत्।